ॐ श्रौत्रारहन्ति चणैर्गुणैर्महर्षिभिरहर्तिमन्तोष्टूयमानोऽप्यगुणो विभुर्विजयतेतरान् पूर्वार्धे कथितास्तुर्यपञ्चमाध्यायवर्तिनः प्रत्यया अथ कथ्यन्ते तृतीयाध्यायगोचराः। नमः सर्वेभ्यः श्रोतृभ्यः। अस्माभिः गतपाठे यद्यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य तत्र उणादिप्रकरणस्य द्वितीयं पाठं पठन्तः स्मः। द्वितीयं पादं पठन्तः स्मः। पादस्यास्य अस्माकं क्रमे तत्र द्वितीयः पाठः गतपाठः प्रवृत्तः। अत्र सर्वादौ तावत् विगतपाठे आरब्धस्य तत्र वञ्चितञ्चि इत्यादि सूत्रस्य अवशिष्टानि उदाहरणानि अस्माभिः साधितानि। तत्र उद्रः, जलचरः, श्वित्रं, कुष्ठम् इत्यादीनि। ततः तत्र क्रमशः वृत्रः, वीरः, नीरं, पद्रः, मद्रः, मुद्रा, खिद्रः, छिद्रं, भिद्रं, मन्द्रः, चन्द्रः, चन्दः, दह्रः, दभ्रः इति साधितानि उदाहरणानि। तत्र वसधातुः अपि मध्ये पठितः। ततः रकि अष्टाध्यायीस्थसूत्रद्वारा कश्चन विशेषः पठितः। नरपरसृपिसृजिस्पृशिस्पृहि सवनादीनाम् इति। रेफस्य सकारस्य सृप्यादीनां सवनादीनां च मूर्धन्यः न स्यात् इति अस्य सूत्रस्य अर्थः दृष्टः। पूर्वपदात् इति प्राप्तः प्रतिषिध्यते इति वृत्तिः भूयोऽभिप्राया। तेन शासिवसिकसीनां च इति प्राप्तमपि न उस्रः रश्मिः, अन्यथा उष्रः इति किमपि अनिष्टं रूपं भवति स्म। उस्रा, वाश्रः, वाश्रं मन्दिरं, वाश्रः दिवसः, शीरः अजगरः, हस्रः मूर्खः, सिद्धः साधुः, शुभ्रं, बाहुलकात् मुसेरक मुस्रम् उदश्रु इति इमानि उदाहरणानि अत्र चर्चितानि। ततः अग्रे चकिरम्योरुच्चोपधायाः इति सूत्रं पठितम्। तत्र चक् अपि च रम् आभ्यां धातुभ्यां चक् अपि च रम् एवम् आभ्यां धातुभ्यां रक् इति प्रत्ययः भवति। धातोः उदायः च उदादेशः भवति। चुक्रम् इति रूपं साधितम् अम्लद्रव्यार्थे। अरुणार्थे रुम्रः इति च उदाहरणम् अस्माभिः साधितम्। ततः वौकसेः इति अग्रिमं सूत्रं पठितम्। वि शब्दे उपपदे कसधातोः रक् इति प्रत्ययः भवति इति तत्र सूत्रस्य उदाहरणं, सूत्रस्य अर्थः दृष्टः। उपधायाः उदादेशश्च। तत्र विकुस्रः इति चन्द्रार्थे प्रयोगः साधितः। तदनन्तरम् अमितम्योर्दीर्घश्च इति अग्रिमं सूत्रं पठितम्। अं धातोः तं धातोः च तत्र रक् प्रत्ययः भवति, दीर्घश्च भवति। आम्रं ताम्रम् इति तत्र रूपद्वयम् अस्माभिः साधितम्। ततः निन्देर्नलोपश्च इति अग्रिमं सूत्रं पठितम्। निन्दधातोः रक् प्रत्ययः भवति, धातोः नकारस्य च लोपः भवति, निद्रा इति रूपं साधितं। ततः अर्धेर्दीर्घश्च अर्धधातोः रकि परतः धातोः दीर्घोऽपि भवति, आर्द्रम् इति रूपं साधितं। शुचेर्दश्च तत्र शुचधातोः रकि परतः दकारान्तादेशोऽपि भवति, धातोः शूद्रः दीर्घोऽपि भवति उकारस्य, तथा अनुवृत्त्या लभ्यते दीर्घार्थः शूद्रः इति साधितं। ततः
दुरीणो लोपश्च इति दुरि उपपदे इणधातोः रकि सति तत्र धातोः लोपः अपि भवति इति गच्छत्येव इतः। अतः दुःखेन एयते प्राप्यते इति दूरम् इति साधितं। ततः कृतेश्चः क्रूचा इति अग्रे सूत्रं पठितं। कृतधातोः रकप्रत्ययः भवति, धातोः चकारान्तादेशः भवति, पक्षे क्रू इति आदेशोऽपि धातोः स्थाने भवति। कृच्छ्रं क्रूरः इति उदाहरणद्वयं साधितं। ततः रोदेर्णिलुक्चा इति अग्रिमं सूत्रं पठितं। रुदधातोः ण्यन्तात् रकप्रत्ययः भवति, णेः लुक् च भवति, रुद्रः इति रूपं साधितं। ततः रोदेर्णिलुक् च इत्येव अन्तिमं सूत्रं गतपाठे प्रवृत्तं। गतपाठस्य अन्ते व्याख्यापङ्क्तयः अस्माभिः इत्थं लक्षिताः। कृतेश्चः क्रूच कृतिछेदने इत्यस्मात् रक् स्यात्, प्रकृतेरन्त्यस्य तकारस्य चकारादेशः। क्रू इति अनेकाल्त्वात् सर्वादेशः स्यादित्यर्थः। स्यात् कष्टं कृच्छ्रमाभीलं त्रिष्वेषां भेद्यगामि यत्, देवभूयादिकं तद्वत् कृच्छ्रं सान्तपनादिकं। वृशंसो घातुकः क्रूरः, प्रायो धूर्तस्तु वञ्चकः इत्यमरः। रोदेर्णिलुक् च रुधिर अश्रुविमोचने, ण्यन्तात् अस्मात् रक् प्रत्ययः णेर्लुक् च स्यात्। णेरनिटि इति लोपे सिद्धे लुग्वचनं प्रत्ययलक्षणेन गुणाभावार्थम्। णेरनिटि इत्यनेन सिद्धे लुग्वचनमत्र गुणः यथा न स्यात् तदर्थम्। रोदयतीति रुद्रः इति रकि रूपम्, रकि परतः इदं रूपम् अत्र सिद्धं भवति। एतावान् व्याख्याभागः, एतावत्पर्यन्तः व्याख्याभागः अस्माभिः गते पाठे पठितः। अयं द्वितीयः पाठः उणादिप्रकरणस्य प्रथमपादस्य प्रवृत्तः अभूत्। अधुना तावत् अस्मत्क्रमे उणादिप्रकरणस्यास्य द्वितीयस्य पादस्य तृतीयः पाठः आरब्धः भवति। तत्र अग्रिमं सूत्रम् इदानीं पठनीयं वर्तते। मूले व्याख्यायाञ्च अग्रे सूत्रं दृश्यते। बहुलमन्यत्रापि संज्ञा छन्दसोः इति अस्ति। तत्र बहुलम् इति प्रथमान्तं पदम्, अन्यत्र इति अव्ययं भवति, अपि इत्यपि अव्ययं भवति, संज्ञा छन्दसोः इति तत्र सप्तमी विभक्तेः द्विवचनान्तं भवति। संज्ञा च छन्दश्च, संज्ञा छन्दसि तयोः, संज्ञा छन्दसोः इति इतरेतरयोगद्वन्द्वः अत्र अवगन्तव्यः। तत्र प्रकृते रोदेर्णिलुक् च इत्यतः निलुक् इति अनुवर्तते। व्याख्याता कथयति संज्ञा छन्दसोः अन्यत्रापि धात्वन्तरात् प्रत्ययान्तरेऽपि। पूर्वं तु रकः प्रसङ्गः आसीत्, रक् इति प्रत्ययस्य प्रसङ्गः आसीत्, परन्तु अत्र प्रत्ययान्तरेऽपि बहुलं णेर्लुग् वक्तव्येत्यर्थः। णेः लुग् बहुलं वक्तव्यः, बहुलप्रवृत्त्या भवति इति भावः। संज्ञाविषये गम्यमाने, उदाहरणे च गम्यमाने। सम्यक्। तर्हि तत्र कथयति संज्ञायाम् उदाहरणं बृंहयति इति, वर्धयति प्रजा इति ब्रह्मा। सम्यक् इत्यस्ति।
तर्हि प्रकृते आम् मूले उदाहरणं पश्यामश्चेत् मूले वचनं पश्यामश्चेत् मूले उक्तम् अणिलुग् इत्येव इति, परन्तु बहुलं भवति। बहुलद्वारा एव अयमर्थः अपि अस्माभिः अत्र अवगन्तव्यः यत् धात्वन्तरात् प्रत्ययान्तरे सति अपि परतः अणेः लुक् बहुलं वक्तव्यः इति। तत्र अस्तु, संज्ञायाम् उदाहरणं बृंहयति वर्धयति प्रजा इति ब्रह्म। तर्हि बृंह इति धातोः णिच प्रत्ययः भवति। तस्मात् णिचः नाम तस्मात् णियन्तात् प्रकृते प्रत्ययान्तरं विधेयं भवति। बृंह ततश्च मनिन् प्रत्ययः भवेत् खलु, यद्यपि तद्विषये अत्र चर्चा न कृता वर्तते, अतः एव तस्य मन् इति अवशिष्येत्। ब्रह्मन् इति खलु मूलशब्दः भवति, मनिन् प्रत्ययः भवेत् ण्यन्तात्। सम्यक्। तर्हि बृंह धातुः कः? बृंहि इति धातुः। बृंह मन् णेः लुक्। इदानीं रक् परतः नास्ति, न च अयं रुद् धातुः वर्तते। अतः बृंह मन्। पुनः मनः अत्र कित्वादिकं दृष्ट्वा प्रकृते अनुस्वारलोपः कर्तव्यः। बृह् मन् ब्रह्मन्। अपि च प्रकृते धातु विद्यमानस्य ऋवर्णस्य रेफः अपि कर्तव्यः भवेत्। एतां सर्वां प्रक्रियां वक्तुं वयं चतुर्थे अध्याये बृंहेर्नोच्च इति उणादिसूत्रमेकं पठिष्यामः। परन्तु व्याख्याता अत्र संज्ञायाम् उदाहरणं णेः लुकः विषये इदं कथयन् अस्ति। सम्यक्। ततः अग्रे कथयति। आं नाम ब्रह्मन् इति शब्दे सिद्धे ततः पुंसि ब्रह्मा ब्रह्माणो ब्रह्माणः इत्यादीनि रूपाणि सिद्धानि भवन्ति। नपुंसकलिङ्गे तु ब्रह्म ब्रह्मणि ब्रह्म ब्रह्मणि ब्रह्माणि इति कर्मन् शब्दवदेव रूपाणि भवन्ति। एवं खलु। व्याख्याता कथयति छन्दसि तु वर्धन्तु त्वा सुष्ठुतयः वर्धयन्तु इत्यर्थः इति कथयति। न छन्दसि इदम् उदाहरणमत्र भवति इति भावः। तर्हि प्रकृते वर्धन्तु त्वा सुष्ठुतयः इति वर्धन्तु इत्येतस्य अर्थः कः भवति? वर्धयन्तु इति अर्थः भवति। नाम तत्र णिचः श्रवणं न भवति। वृद्धधातोः तिप् प्रत्यये परतः णेर्लुक् बहुलमन्यत्र संज्ञाछन्दसोः इत्यनेन उणादिसूत्रेण भवति इति भावः। ण्यर्थस्तु तत्र भवति, लुक् भवति तत्र णे इति कथयति। बाहुलकात् संज्ञाछन्दसोरभावेऽपि क्वचित् भवति इति। बहुलग्रहणसामर्थ्यं क्वचिदन्यदेव इति खलु उच्यते। अतः संज्ञात्वं यत्र गम्यमानं न भवति अथवा तत्र छन्दसः विषयः यत्र न भवति ततः भिन्नविषये नाम लोकेऽपि क्वचित् दृश्यते इति भावः। वान्तिपर्णशुष इति मूले पश्यतु। वान्तिपर्णशुषो वातास्ततः पर्णमुचोपरे ततः पर्णरुहो वान्ति ततो देवः प्रवर्षति इति। एवं खलु। अयं कस्यचित् काव्यस्य श्लोकः भाति। तर्हि प्रकृते वस्तुतः उदाहरणं किं? पर्णशुषः पर्णमुचः पर्णरुहः
इत्यादीनि अत्र उदाहरणानि सन्ति। कथयति प्रथमतः व्याख्याता श्लोकस्य अन्वयं कथयति। प्रथमतः पर्णशुषः वाताः वान्ति, पर्णं शोषयन्ति इत्यर्थः। वान्ति पर्णशुषः वाताः इत्युक्तं खलु। पर्णशोषानन्तरं पर्णमुचो वाताः वान्ति। सम्यक्। पर्णशोषानन्तरं पर्णमुचः ये वाताः सन्ति ते वान्ति। ततः पर्णम् अग्रे किमुक्तं श्लोकं मूलेऽपि पश्यामः। वान्ति पर्णशुचः वाताः ततः पर्णमुचो वरे, ततः पर्णरुहो वान्ति ततो देवः प्रवर्षति। नाम वृष्टिक्रमः अत्र वर्तते। व्याख्याता पर्णं मोचयन्ति इति पर्णमुचः, सम्यक्। पर्णं शोषयन्ति इति पर्णशुचः इति पूर्वं विग्रहः द्रष्टव्यः। अग्रे पर्णमोचनानन्तरं पर्णरुहः वाताः वान्ति। नाम कीदृशाः वाताः अधुना ते पर्णरुहः, पर्णं रोहयन्ति इति पर्णरुहः खलु। ततो देवः वृष्टिं करोति इत्यर्थः। सम्यक् अवगतः खलु श्लोकस्य अर्थः। नाम अत्र ऋतुक्रमविशेषः कश्चन वर्तते। एवं खलु ग्रीष्मकालस्य आरम्भे इव तत्र तादृशाः वाताः भवन्ति ते पर्णानां पातनं कुर्वन्ति, पर्णानि शोषयन्ति, अतः ताः पर्णशुषः। ते वाताः पर्णशुषः जायन्ते। ततः पर्णं मुचः अपरे किञ्चित् कालानन्तरं तेषां पातः भवति। वायुना एव खलु तद् भवति। यदा वायुः वेगेन चलति सर्वाणि पर्णानि अधः पतन्ति। ततः पर्णरुहो वान्ति, पुनः नूतनानि पर्णानि आयान्ति वृक्षेषु। तत्रापि वाताः कारणीभूताः भवन्ति एव खलु, यतः वृक्षाः अपि वातानां ग्रहणं कुर्वन्ति। तत्कारणेन तेषां विकासः जायते, नूतनानि पर्णानि आयान्ति। ततः देवः वर्षति, ततः देवस्य वर्षणं भवति इति। देवः नाम जलदेवः इति भावः। व्याख्याता अत्र संज्ञात् छन्दसोः अभावे अपि अणेः लुकु इति। क्व पर्णशुषः पर्णं शोषयन्ति अत्र अस्ति। पर्णोपपदे शुषधातोः हेतुमति च इत्यस्मात् णिच् इति प्रत्ययः भवति। तस्मात् क्विप् प्रत्ययः भवति कृत् कर्तृर्थकः। ततः प्रकृतसूत्रेण णिचः लुक् भवति। अतः णिचः लुकि सति तत्र शोषयन्ति तत्र लघुपदगुणोऽपि न भवति। निमित्तापाये नैमित्तिकस्यापि पायः। अतः पर्णशुष इति मूलशब्दः भवति, तस्य बहुवचने इदं वर्तते पर्णशुषः इति। तद्वदेव पर्णानि मोचयन्ति इति विग्रहे णेर्लुकि सति तदेव क्विबादिकं सर्वं भवति। पर्णं मुच् इति शब्दः जायते। पर्णमुक् पर्णमुचौ पर्णमुचः इमानि रूपाणि भवन्ति। पर्णरुहः पर्णानि रोहयन्ति, अत्रापि णिचः लुक् भवति। पर्णरुह इति शब्दः जायते, बहुवचने तु पर्णरुहः इति भवति। एवं खलु। अतः बहुलमन्यत्रापि दृश्यते। बहुलग्रहणसामर्थ्यात् प्रकृते संज्ञाभावे अपि च वेदविषयाभावे सत्यपि णेः लुक् दृश्यते। धात्वन्तरात् विहितस्य प्रत्ययान्तरे परतः च विहितस्य अणेः लुक् अन्यत्रापि दृश्यते। अन्यथा गतसूत्रेण तु तत्र रुदधातोः विहितस्य अणेः एव लुक् रकि परतः भवति स्म इति भावः। इति अत्र कश्चन विशेषः भवति। अग्रिमं सूत्रमधुना पठामः। सूत्रं भवति जोरी च। जोरी
जोः इति प्रथमं पदं भवति पञ्चमी विभक्तेः एकवचनम्। ई इति लुप्तप्रथमाकं भवति। च इति अव्ययपदं भवति। स्फायितञ्चि वञ्चि इत्यतः रक् इति अनुवर्तते। व्याख्याता कथयति जु इति सौत्रः धातुः। जुचङ्क्रम्य दन्द्रम्य इत्यादि इत्यादि सूत्रे अष्टाध्याय्याः सूत्रे पठितः खलु सः धातुः। जु इति सौत्रः धातुः। अस्मात् रक् स्यात्। जु र ईकाराश्चान्तादेशः इत्यर्थः। जीर सम्यक् इति सिद्ध्यति। जीर इति व्याख्याता कथयति जीरस्तु जरणे खड्गे इति मेदिनी। मूले कथयति जीरः अणुः। अणु इत्येतस्यापि नामान्तरं भवति। ज्यश्च इत्येके कथयति ज्यावयो हानौ अस्माद्रखि ग्रहिज्या इति सम्प्रसारणं पूर्वरूपं हलः इति दीर्घे जीर इति रूपमित्यर्थः। इदमेव च सम्यक्। अत एव भाष्ये धातुलोपे जीवेरदानुः इति वार्तिकस्य प्रत्याख्यानार्थं नैतद्जीवे रूपम् अपि तु ज्याधातोः रखि इति उक्तं। पश्यन्तु। अतः जोरि च इति अत्र ज्यश्च इति नाम जः ई च इति वक्तव्यम् इति भावः। अस्तु। भाष्ये तु न धातुलोपसूत्रे अयं प्रसङ्गः अस्ति। तत्र दृष्ट्वा इतोपि स्फुटः भवितुम् अर्हति। अस्तु। अग्रिमं सूत्रं पठामः। मूले व्याख्यायां च सूत्रं दृश्यते। सुसूधागृधिभ्यः क्रन् इति अस्ति। तत्र सुसूधागृधिभ्यः इति पञ्चम्यन्तं पञ्चमी विभक्तेः बहुवचनान्तं भवति। क्रन् इति प्रथमान्तं प्रथमाविभक्तेः एकवचनान्तं भवति। तत्र केषां धातूनाम् अत्र द्वन्द्वः वर्तते तद् व्याख्याता कथयति। शुष अभिषवे शूं प्राणिगर्थविमोचने दुधाय धारणपोषणयोः गृधु अभिकाङ्क्षायाम् येषां द्वन्द्वात् पञ्चमी। सम्यक्। एभ्यः क्रन् प्रत्ययः स्यात् इति। क्रन् कित् वर्तते, नित् च वर्तते, र इति अवशिष्यते। सम्यक्। तर्हि शून्य अभिषवे इति धातुः न सः शोपदेशः धातुः वर्तते। शकारस्य सकारः भवति। अतः सु इति लभ्यते। ततः क्रनि सति सुर्र विभक्तिकार्ये सुरः इति सिद्ध्यति। कित्वान्न गुणः। क्रनः कित्वं गुणाभावाय। नित्वं तु स्वरार्थे। कथयति रका सिद्धे क्रविधिः नित्स्वरार्थः। क्रन् विधि तत्र नकारः मम टीकायां लुप्तः वर्तते। तत्र योजनीयः। क्रन् विधिः नित्स्वरार्थः। सुराहलिप्रियाहाला इत्यमरः। एवं शब्दान्तरे अपि अयं शब्दः दृश्यते। अर्थान्तरे अपि अयं शब्दः स्त्रीलिङ्गे दृश्यते इति भावः। हलिप्रिया। अस्तु। तत्र सुरः इत्येतस्य देवता इत्यपि अर्थः भवति। सूर्यः इत्यपि अर्थः भवति। नैव देवता इति। सूर्यः तु सूर्य इत्येतस्य भवति। अस्तु। अग्रिमः धातुः शूं प्राणिगर्भविमोचने। तत्र उदाह्रियते सूर् इति। सोऽपि शोपदेशः। अतः धात्वादेशः सः इति भवति। अतः सु क्रन् सूर्र विभक्तिकार्ये सूरः इति सिद्ध्यति। व्याख्याता कथयति सूरसूर्यार्यमादित्यद्वादशात्मदिवाकराः इत्यमरः। एते पर्यायशब्दाः भवन्ति सूर्यादयः। ततः
अग्रिमः धातुः वृधाय धारणपोषणयोः। धा क्रन् धार व्याख्याता कथयति धीर इति गुमास्थेति त्वं गुमास्थकापदः इत्यनेन ईत्वं भवति। धीर सम्यक्। अग्रे कथयति धीरो मनीषी ज्ञः प्राज्ञः इत्यमरः इति उच्यते। सम्यक्। ततः अन्तिमः धातुः सूत्रे पठितः गृधु अभिकाङ्क्षायां गृधिभ्यः इत्युक्तं खलु। अतः अस्मात् क्रनि गृध्रः इति सिद्ध्यति। गृध्र इति शब्दस्य तदेव बृहत्पक्षिविशेषः श्येनः इति वा तादृशः गृध्र इत्युच्यते। अस्तु, अग्रिमं सूत्रं मूले व्याख्यायां च दृश्यते। शुसिचिमीनां दीर्घश्च इति। तत्र शुसिचिमीनाम् इति सप्तमी विभक्तेः बहुवचनान्तं भवति, दीर्घः इति प्रथमान्तं भवति, च इति अव्ययपदं भवति। शु इत्यादीन् धातून् परिचाययति व्याख्याता। शुगतौ सि इत्यनेन सिय बन्धने, चि इत्यनेन चियचयने, मी इत्यनेन डुमिय प्रक्षेपणे एभ्यः क्रन् स्यात्। गतसूत्रात् क्रन् अनुवर्तते। सुसूतः गृधिभ्यः क्रन् इत्यतः। प्रकृतिभूतानाम् येषां दीर्घश्च इति। एवं खलु। अग्रे गते शुगतौ इत्यस्य धातुपाठे अदर्शनादाः शुः सौत्र इति मूले उक्तं। शुः सौत्रः अत्रैव सूत्रे पठ्यते इति कृत्वा सौत्रत्वम् अस्य धातोः ग्राह्यम्। अर्थः कः स्वीक्रियमाणः अस्ति? शुगतौ गत्यर्थकः। अस्तु, लक्ष्यानुरोधेन तथा अर्थः सामान्यतया निर्णीयते। शूरः इति उदाहरणं। तर्हि शूधातोः क्रन् सुसिचि इत्यादि सूत्रद्वारा अपि च प्रकृतेः दीर्घः शूर विभक्तिकार्ये कृते शूरः इति सिद्ध्यति। सम्यक्। ततः तत्र अग्रे धातुः भवति सि। षिय इति धातुः उक्तः खलु, तस्य धात्वादेशः स इत्यनेन सकारः भवति। क्रन् सीर प्रकृतेः दीर्घः सीरं। शूर इति तु अर्थः प्रसिद्धः। सीरम् अर्थात् हलम् अथवा सूर्यः। सम्यक्। तदनन्तरं चियचयने इति धातुः पठितः खलु, तस्य उदाहरणं चि क्रन् प्रकृतेः दीर्घः चीर चीरमिति। व्याख्याता कथयति माणिक्यभाष्यसिन्दूरचीरचीवरपिञ्जरम् इत्यमरः। एते पर्यायशब्दाः भवन्ति। ततः डुमियप्रक्षेपणे इति धातोः मीरः। मी धातोः रूपं व्याख्याता कथयति। मूले च उक्तं समुद्रः। मीरः इति समुद्रार्थे प्रयुज्यते शब्दः। सम्यक् इति एतावान् विशेषः अस्मिन् सूत्रे। अग्रे मूले व्याख्यायां च सूत्रं दृश्यते वाविन्धेः इति। तत्र वौ इति सप्तम्यन्तं भवति, इन्धेः इति पञ्चमी विभक्तेः एकवचनान्तं भवति। तत्र वावुपपदे इन्धी, इन्धे नाम इन्धीदीप्तौ इति अस्ति खलु। इन्धीदीप्तौ इत्यस्मात् क्रन् स्यात् इत्यर्थः। सुसूधादिसूत्रात् क्रन् इति अनुवर्तते। सम्यक्। तर्हि
वि उपसर्गपूर्वात् इन्ध धातोः क्रन् क्रनः र इति अवशिष्यते। सम्यक्। अतः प्रकृते उदाहरणं भवति वीध्रं विमलम्। अनिदितां हलोपधायाः इत्यनेन इन्धधातोः नकारस्य अर्थात् अनुनासिकस्य लोपः भवति। तदेव कथयन्ति व्याख्याता अनिदिताम् इति न लोपः, वीध्रं तु विमलात्मकम् इत्यमरः। विमलं निर्मलं गगनं वायुः अग्निः एते अर्थाः अत्र भवन्ति। अयमेव विशेषः अस्मिन् सूत्रे भवति। अग्रिमं सूत्रं दृश्यते मूले व्याख्यायाञ्च वृधिवपिभ्यां रन् इति। वृधिवपिभ्याम् इति पञ्चमी विभक्तेः द्विवचनान्तं भवति। रन् इति प्रथमान्तं भवति। वृधिश्च वपिश्च वृधिवपी ताभ्यां वृधिवपिभ्यां। सम्यक्। ततः तत्र सूत्रार्थः उच्यते। व्याख्यात्र वृधुवृद्धौ डुवप बीजसन्ताने। मूले तु इकानिर्देशः अस्ति उभयोः अपि धातुः। आभ्यां रन् प्रत्ययः स्यात्। वर्ध्रं चर्म वृधधातोः रन् लघुपदगुण उरन्रपरः वर्ध र वर्ध्रा कोऽर्थः चर्म इति अर्थः। रनि उपधा गुणः तदुक्तमेव। अस्तु। वप्रः प्राकारः। अस्तु। व्याख्यातः ततः पूर्वं किं कथयति? नध्री वर्ध्री वर्त्रा स्यात् इत्यमरः इति शब्दान्तराणि कोशे अपि सन्ति इति पर्यायशब्दान्तराणि। ततः वप्र इति तद् वपधातोः रनि वप्र विभक्तिकार्ये प्रः इति सिद्ध्यति। अग्रे कथयति वप्रस्तापे पुमानस्त्री वेणुक्षेत्रचये तटे इत्यमरः। प्राकारः इत्यपि अर्थः मूले उक्तः। अस्तु। अयं विशेषः अस्मिन् सूत्रे भवति। अग्रे सूत्रं वर्तते। व्याख्याता इङ्गितं करोति रुज्रेन्द्राग्र। मूले पश्यामश्चेत् रुज्रेन्द्राग्रवज्रविप्रकुब्रचुब्रक्षु क्षुरखुरभद्रोग्रभेरभेलशुक्र शुक्लगौर वन्रेरामालाः इति इदं सूत्रं भवति। सूत्रे एकमेव पदं वर्तते। प्रथमाविभक्तेः बहुवचनान्तमिदं भवति। अत्र विग्रहः द्रष्टव्यः। रुज्रश्च इन्द्रश्च अग्रश्च वज्रश्च विप्रश्च कुब्रश्च चुब्रश्च क्षुरश्च खुरश्च भद्रश्च उग्रश्च भरेश्च नैव भेरश्च भेलश्च शुक्रश्च शुक्लश्च गौरश्च वन्रश्च इरा च माला च। रुज्रेन्द्राग्रवज्रविप्रकुब्र चुब्रखुर क्षुरखुर भद्रोग्रभेरभेलशुक्र शुक्लगौर वन्रेरामालाः इति। अत्र इतरेतरयोगद्वन्द्वः भवति। प्रथमाविभक्तेः बहुवचनान्तं च इदं भवति। व्याख्याता किं कथयति इति पश्यामः। ऋज गतिस्थानादिषु इति परमैश्वर्ये अगिगतौ वजगतौ डुवप बीजसन्ताने कुबि आच्छादने चुबि वक्त्रसंयोगे क्षुरविलेखने खुरच्छेदने भदि कल्याणे उचसमवाये निभीभये शुचशोके गुं अव्यक्ते शब्दे वनसंभक्तौ इणगतौ मामाने एते रन्नन्ताः निपात्यन्ते। सम्यक्। तदेव मूलेपि उक्तं खलु रन्नन्ता एकोनविंशतिः। नाम रन् प्रत्ययान्ताः एते एकोनविंशतिः शब्दाः निपात्यन्ते। पृथक् पृथक् एकोनविंशतिः
एकोनविंशतेः सूत्राणां करणापेक्षया येषां निपातनमेव अत्र क्रियते इति भावः। सम्यक्। ततः अग्रे कथयति। ऋज्र इत्यत्र उपधागुणमाशङ्क्याः निपातनादिति। नाम रनिपरतः तर्हि ऋज धातोः उपधागुणः स्यात् खलु, तर्हि अर्ज्रम् इति स्यात्, ऋज्रम् इति न स्यात्, ऋज्रः इति न स्यात्। एवं खलु। अतः निपातनादेव गुणाभावः। रुद्रो नायकः, नायकस्य कृते अयं शब्दः प्रयुज्यते। ऋज्रः नायकः। सम्यक्। इति परमैश्वर्ये इति अग्रिमः धातुः तत्र अस्ति। ततः रकि इन्द्रः इति भवति। इदित्वात् नुम् भवति। इन्द्र इन्द्र विभक्तिकार्ये कृते इन्द्रः इति सिद्ध्यति। ततः अङ्गेर्नलोपः अगिगतौ इत्यस्ति खलु, निपात्यते। अतः अग् अनग् र नलोपः नाम इदितो नुम् धातुः इत्यनेन नलोपः प्राप्तः भवति। अतः अनग् र नकारस्य लोपः सति अग्र अग्र विभक्तिकार्ये कृते अग्रम् इति सिद्ध्यति। तदेव कथयति अगिधातो ऋगित्वात्, इगित्वात् इति न इदित्वात् इति वक्तव्यं वस्तुतः न वा। यतः इदितो नुम् धातोः इत्यनेन खलु नुम् भवति। अतः अस्तु। इदित्वादाः अङ्गेर्नलोप इति शेषं स्पष्टं, नाम अग्रे किमपि वक्तुं नास्ति, सर्वं स्पष्टमेव अस्ति। अस्तु, तर्हि वयं पश्यामः स्वयं। ततः वज गतौ इति धातुः उक्तः खलु व्याख्यात्र। ततः रनि वज्रः इति सिद्ध्यति। व्याख्याता कथयति, मूले कथयति वज्रः अस्त्री हीरके पवौ। नाम एते अर्थाः अथवा एते पर्यायशब्दाः वज्रः इत्येतस्य भवन्ति। अग्रे टुवप् बीजसन्ताने वपधातोः रनि व्याख्याता कथयति उपधायाः इत्वं नाम निपात्यते। वप्र इत्वं विप्र विभक्तिकार्ये विप्रः इति शब्दः सिद्धः भवति। अग्रे कुब्र इति शब्दः अस्ति, तत्र कुबि आच्छादने इति धातुः भवति। तत्र व्याख्याता कथयति कुम्बिचुम्ब्योर्नलोपः, कुबि अपि च चुबि वक्त्रसंयोगे इति भवति। इदित्वात् नलोपः प्राप्तः भवति, तस्य नलोपः भवति। अतः कुब्रं कुब्रन् कुब्र विभक्तिकार्ये कुब्रं कोऽर्थः अरण्यम्। एवं चुब्रन् चुब्रं कोऽर्थः मुखम् इत्यर्थः। सम्यक्। एवं खलु। ततः अग्रे धातुः भवति क्षुर इति। क्षुरविलेखने इत्यस्ति अग्रे धातुः। तर्हि तस्मात् रेफः नाम रन् इति प्रत्ययः भवति। रेफलोपे अगुणः नाम क्षुर इति धातोः यः रेफः तस्य लोपः भवति। अतः क्षुर र क्षुर अगुणः, लघुपदगुणः अपि न भवति, क्षुरः इति सिद्ध्यति। एवं खलु। तत्र तद् छुरिकाविशेषः येन कर्तनं क्रियते, सः क्षुरः। अग्रे खुरछेदने खुरधातोः व्याख्याते खुरछेदने रलोपो गुणाभावश्च। न खुरधातोः रलोपः भवति, गुणस्य च अभावः भवति, खुरः इति सिद्ध्यति। खुरः। अग्रे भदि कल्याणे इदित्वानुं प्राप्तः भवति, तस्य लोपः भवति। भद्रन् भद्रं कल्याणम् इत्यर्थः। अग्रे उच्च समवाये रक् प्रत्ययः रन् भवति। रन् चस्य गः निपातनादेव
उग्र उग्रः विभक्तिकारे उग्रः इति रूपं सिद्ध्यति सम्यक्। ततः ञिभिः भये अत्र भी इति धातोः रन् इति प्रत्ययः भवति। भी र ततश्च प्रकृते गुणः ईकारस्य एकारः सार्वधातुकारधातुः एवं खलु। भेरी भेर स्त्रीत्वविवक्षायां तत्र प्रत्ययः कश्चन द्रष्टव्यः। प्रायः गौरादिगणे अन्तर्भावः द्रष्टव्यः भेरशब्दस्य। अतः शीतगौरादिभ्यश्चित्तेन तत्र ङीषि सति भेरी इति सिद्ध्यति। पक्षे लः खलु भेर भेल इत्यपि दृश्यते खलु सूत्रे। अतः पक्षे लः नाम लत्वमपि भवति लकारस्य। अतः भेल इति शब्दः सिद्ध्यति। व्याख्याता कथयति भेलः जलतरणद्रव्यं, जले तरणं यस्य भवति तादृशं द्रव्यं भेलः इत्युच्यते। अग्रे शुचशोके इति धातोः रकि सति तदेव कथयति शुचेश्चस्यकः शुक्रः रनि सति शुक्रः इति प्रयोगः भवति। पक्षे लः शुक्लः अस्ति खलु शुक्रशुक्लमूले सूत्रे। गौर इति अस्ति अग्रे गुङ् अव्यक्ते शब्दे तदेव कथयति व्याख्याता गुङ् वृद्धिः नाम रनि परतः वृद्धिरपि निपात्यते। गौ रन् गौर्रा गौरः अरुणे सिते पीते इति उच्यते। अग्रे वन्र इति साधनीं तदर्थं वनसम्भक्तौ इति धातुः अत्र स्मार्यते ग्रन्थकारेण। वनसम्भक्तौ रनि वन्रः विभागी इति अस्य अर्थः भवति, विभागी इति। ततः अग्रे वन्र एतदनन्तरम् इरा इति भवति। तत्र इणगतौ इति व्याख्यातः इणः गुणाभावः नाम रनि परतः गुणाभावः भवति। इरा मध्ये च वारिणी जलार्थे अपि प्रयुज्यते मध्यार्थे अपि प्रयुज्यते इरा इति शब्दः। मामाने इति अन्तिमः धातुः रनि सति मामाने माला लत्वं च अत्र निपात्यते माला इति भवति इति भावः। इति एतावान् विशेषः वज्र इत्यादि सूत्रे भवति। सम्यक् अग्रिमं सूत्रम् अधुना वयं पठामः। मूले व्याख्यायां च सूत्रं दृश्यते। तत्र समिकस उकन् अपि च गतसूत्रस्य तत्त्वबोधिनीं यदि पश्यामः तर्हि सः कोशानां पर्याप्तानि उदाहरणानि दत्तवान् अस्ति। मेदिनी वा अमरः वा अस्तु। सामान्येन अर्थचर्चा अत्र मूलेपि कृता एव। प्रसिद्धाश्च केचन शब्दाः वर्तन्ते एव येषाम् अर्थः स्पष्टः एव। विशेषार्थावगमनाय तु कोशाः अपि द्रष्टव्याः। अस्तु समिकस उकन् इत्यस्ति अग्रिमं सूत्रं। समी इति सप्तम्यन्तं कसः इति पञ्चम्यन्तम् उकन् इति प्रथमान्तम्। व्याख्याता कथयति कसगतौ इत्यस्मात् समी उपपदे उकन् प्रत्ययः स्यात्। उकन् प्रत्ययः इत्यर्थः। एवं खलु लक्ष्यं वर्तते सङ्कसुकः। व्याख्याता कथयति सङ्कसुक इति रूपं। तर्हि सङ्कस् उकन् उकनः उक इति अवशिष्यते। सङ्कस उक सङ्कसुक मकारस्य अनुस्वारः भवति सङ्कसुक। तत्र मूले कथयति कसगतौ सम्यक् कसन्ति पलायन्ते जनाः अस्मादिति। एवं खलु सः सङ्कसुकः। कोऽपि दुर्जनस्य सामीप्यम् इच्छन्ति वा? कोऽपि न इच्छन्ति। कुतः? सः सर्वदापि पीडयति, दौर्जन्यं दर्शयति। अतः यत्र क्लेशः तत्र को वा इच्छति।
सामीप्यं कोऽपि नेच्छति इति भावः। अतः सकंसुकः सङ्कसुकः इति भवति। दुर्जनः अस्थिरश्च इत्यपि उच्यते। यः स्थिरो न भवति सोऽपि सङ्कसुकपदवाच्यः भवति इति भावः। अस्तु, अग्रिमं सूत्रं मूले व्याख्यायां च दृश्यते। पचिनशोर् णुकन् कनुमौ च इति खलु। पचिनशोः षष्ठ्यन्तं, पञ्चम्यर्थे षष्ठी प्रायः खलु। णुकन् कनुमौ च, तत्र प्रकृते णुकन् इति द्वितीयं पदं प्रथमान्तं भवति। प्रथमं पदं पचिनशोः, द्वितीयं णुकन्, तृतीयं पदं कनुमौ इति, चतुर्थं च इति। सम्यक्। तर्हि पचिश्च नश्च, पचिनशौ, तयोः पचिनशोः, कनुमौ कश्च नुं च, कनुमौ इतरेतरयोगद्वन्द्वः भवति। सम्यक्। कः सूत्रस्य अर्थः व्याख्याता कथ्यते। डुपचष्पाके णश अदर्शने आभ्यां णुकन् प्रत्ययः स्यात्। सम्यक्। अनयोः क्रमेण, नाम यथासङ्ख्यं क्रमेण कादेशः नुगागमौ च भवत इत्यर्थः। नाम प्रथमस्य धातोः स्थाने तु कादेशः पच् इत्येतस्य स्थाने, द्वितीयस्य तु आदेशः न आगमः, कः नुमागमः इति भावः। इति यथासङ्ख्यनियमं पुरस्कृत्य अयमर्थः लभ्यते। व्याख्यातः णुकनः णित्वात् वृद्धिः पाकुकः नंशुक इति रूपं तावदेव मूले कथितपरिणामः। पचेः कः, अयं कान्तादेशः, अयम् एवम्, अयम् अन्तादेशः भवति। लक्ष्यं किमस्ति, पाकुकः। तर्हि पच्चधातोः णुकन् इति प्रत्ययः, णकारस्य इति संज्ञा, नकारस्य इति संज्ञा, उक इति अवशिष्यते। पच् उक, धातोः कान्तादेशः, चकारस्य ककारः, उपधः वृद्धि अत उपधायाः इति, यतः णुकन् इति णित् अस्ति खलु। पाक् उक, पाकुक, सूपकारः, पाकुकः सूपकारः, एवं खलु। नाम तद् पाकं यः करोति, सूपादि निर्माणं यः करोति, सः पाकुकः भवति, पाचकः इति वक्तुं शक्यते। अग्रे नशेर्नुम्, अस्य नुमागमः भवति। नश् नुम्, नुमः न अवशिष्यते, मित्वात् अन्तावयवः, अतः न उक, नकारस्य अनुस्वारः नश्चापदान्तस्य झरि, क्षन्तव्यं न श उक, अनुस्वारस्य नंश उक, नंशुक, एवं खलु। नाशशीलः, अणुः अथवा अतीव लघुः, एते अर्थाः अस्य द्रष्टव्याः, नंशुकः इति। सम्यक्। इति एतावान् विशेषः अस्मिन् सूत्रे। अग्रिमं सूत्रं पश्यामः। भियः कृकन् इति। भियः इति पञ्चम्यन्तं भवति, कृकन् इति प्रथमान्तं भवति। कृकन् इत्येतस्य उक इति अवशिष्यते। व्याख्याता कथयति ङिभिः भये इत्येतस्मात् कृकन् प्रत्ययः इत्यर्थः। सम्यक्। भीरुक, यत् भियः कृक्लुकनौ इति अष्टाध्याय्याः सूत्रद्वारा अपि सिद्ध्यति वा। कृक् लुकन्, तत्र भीरुः भीलुक इति च सिद्ध्यति, भीरुक इति अपि सिद्ध्यति तत्र वा इति द्रष्टव्यम्। आं, तत्र वार्तिकमस्ति, अष्टाध्यायीसूत्रेण तु न सिद्ध्यति, कृकन् अपि वक्तव्यः, तथा चेत् भीरुक इत्यपि सिद्ध्यति खलु तत्रापि। अस्तु,
अत्र अग्रे कथयति व्याख्याता भीरुकः कारुकः स्रस्तः वा त्रस्तः वा स्यात् भीरुकाः इत्यमरः सम्यक् अस्तु तर्हि विभक्तिकार्ये कृते भीरुकः इति सिद्ध्यति भवतु नाम अग्रिमं सूत्रं पश्यामः व्याख्याता इङ्गितं करोति कुन् शिल्पी मूले पश्यामश्चेत् कुन् शिल्पी संज्ञयोरपूर्वस्यापि इत्यस्ति तत्र कुन् इति प्रथमाविभक्तेः एकवचनान्तं भवति विधीयमानं ततः शिल्पिसंज्ञयोः इति सप्तमीविभक्तेः द्विवचनान्तम् अपूर्वस्य इति षष्ठ्यन्तम् अपि इति प्रथमान्तं भवति शिल्पी च संज्ञा च शिल्पिसंज्ञे तयोः शिल्पिसंज्ञयोः इतरेतरयोगद्वन्द्वः भवति अविद्यमानः पूर्वः यस्य अथवा यस्मात् सः अपूर्वः तस्य अपूर्वस्य एवं खलु इति विग्रहः कः अर्थः व्याख्याता कथयति शिल्पिनि अभिधेये संज्ञायां च गम्यमानायां कुन् स्यात् अपूर्वस्य निरुपपदस्य इत्यर्थः पञ्चम्यर्थे षष्ठी इति प्रकृते अग्रे कथयति अपिपदात् सोपदादपि सम्यक् परन्तु धातुस्त्वत्र न निर्दिष्टः धातुः यः कोऽपि वा भवतु मानव उपपदपूर्वं भवतु अथवा उपपदपूर्वं न भवतु तथापि तत्र कुन् इति प्रत्ययः भवति शिल्प्यर्थे संज्ञायां च गम्यमाने मानव अतएव तदेव अग्रे उदाहरणानि द्रष्टव्यानि रजकः सम्यक् अतः भीधातोः अत्र प्रसङ्गः नास्ति धातोः निर्देशः अत्र नास्ति अस्तु रञ्जरागे इत्येतस्मात् कुनि कुन् रञ्ज वु इति खलु अवशिष्यते तस्य योरणाको इत्यनेन अकादेशः भवति तदेव न लोपे केन न लोपः अनिदिताम् इत्यनेन भवत्येव खलु यतः अयम् इदित् नास्ति अनिदितां हलोपतः याक्निति न लोपे अकादेशे रूपम् अतः रज् अकरजकः तदेव वस्त्रप्रक्षालनम् इति कर्म यस्य भवति सः भवति खलु रजकः इति ततः अग्रे कथयति व्याख्याता कथयति निर्णेजकः स्याद्रजकः शौण्डिको मण्डहारकः इत्यमरः सोपपदादुदाहरति इक्षुकुट्टक इति परन्तु ततः पूर्वमूले उक्तं खलु सत्यम् इक्षुकुट्टक इत्येव अस्ति कुट्टच्छेदने इक्षून् कुट्टयति इति इक्षुकुट्टकः तर्हि प्रकृते इक्षु उपपदात् कुट्ट इति धातोः कुट्टच्छेदने तत्र कुन् प्रत्ययः तस्य अकादेशः कुट्टक इक्षुकुट्टकः इति भवति पुनः कित्वात् लघुपदगुणादिकं तु न भवति अत्र तु अवसरः नास्ति अतः कुट्ट इति उपपदः वर्णः टकारः भवति अतः अस्तु संज्ञायाम् उदाहरति चरक इति कुन् शिल्पि एतावता शिल्प्यर्थे उदाहरति इदानीं संज्ञायाम् उदाहरति चरक इति प्रकृते चर धातु चर गतिभक्षणयोः इति धातोः अयं प्रत्ययः
भवति कुन् इति। कथयति पातकोद्योगचरकतमाल अमलकानडः इत्यमरः एते पर्यायशब्दाः वर्तन्ते। एवं खलु। अग्रे चषकः इति मूलगति चषभक्षणे चषकः चषधातोः णुलि अकादेशे चषकः इति कथयति व्याख्याता चषको स्त्रीपानपात्रं सरकोऽप्यनुतर्षणम् इति अमरः नाम पानपात्रविशेषः चषक इत्युच्यते। सम्यक्। ततः चषभक्षणे चषकः। अग्रे शुनगतौ इत्येतस्मात् कुनिरूपं किं शुनकः धातुः शुनगतौ कुनि तस्य अकादेशः शुनक शुनक विभक्तिकारी शुनकः श्वा इत्यर्थः। सम्यक्। ततः भष भषकः कथयति भषभर्त्सने इत्यस्माद् रूपं भष कुन् अकादेशः भषकः। व्याख्याता कथयति शुनकः भषकः श्वास्यादलर्कस्तु सरोगितः इत्यमरः। अलर्क इत्यपि नाम भवति शुनकस्य। एवं खलु। रोगितः इति अयं विशेषः अस्मिन् सूत्रे। अग्रिमं सूत्रं पठामः। मूले व्याख्यायां च सूत्रं दृश्यते रमेरश्चलो वा इति। रमेः इति पञ्चम्यन्तं पदं भवति। रोरि ढ्रलोपे पूर्वसिद्धिर्गुणः इति इत्यादि सन्धिकार्यमत्र जातम् अस्ति। अस्तु क्व रमे इत्यत्र वस्तुतः रमेः इत्यस्ति पञ्चमी विभक्तेः एकवचनान्तं। रः इति प्रथमान्तं च इति अव्ययं लः इति प्रथमान्तं वा इति अव्ययं। सम्यक्। ततः एवं प्रकृते कुन् शिल्पी इत्यादि सूत्रात् कुन् इति अनुवर्तते। व्याख्याता कथयति अर्थं रमु क्रीडायाम् इत्येतस्मात् कुन् स्यात्। सम्यक्। धातोः रेफस्य लकारस्य वा इत्यर्थः। लकारश्च वा नाम लत्वं विकल्पेन भवति इति भावः। रमको विलासी लमकः रमधातोः कुन् अकादेशः रमकः इति जायते। लत्व पक्षे लत्वं विकल्पेन खलु लमक इति रूपं। सम्यक्। इति एतावान् विशेषः अस्मिन् सूत्रे। अग्रिमं सूत्रं पठामः जहातेर्द्वे च इति। तत्र जहातेः इति पञ्चम्यन्तं द्वे इति प्रथमान्तं च इति अव्ययपदं भवति। सम्यक्। कुन् शिल्पी इत्यादि सूत्रात् कुन् इति अनुवर्तते। व्याख्याता सूत्रार्थं कथयति। किं कथयति ओहाक्त्यागे अस्मात् कुन् स्यात् धातोर्द्वित्वं स्यादित्यर्थः। सम्यक्। धातोः द्वित्वं च स्यात् इत्यर्थः इति सूत्रस्य अर्थः। किम् उदाह्रियते जहकः त्यागी कालश्च नाम त्यागी इत्यपि अर्थो भवति कालः इत्यपि अर्थः भवति इति भावः। तर्हि कः धातुः ओहाक्त्याग् तर्हि हा हा कुन् हा हा गुहा हा अक अभ्यासकार्यं सर्वं भविष्यति। ह्रस्वः ह हा क कुहोश्चुः झ हा क अभ्यासे चर्चा ज हा क। ततः आतो लोपे इति चैतन्येन आकारस्य लोपे सति ज ह अक अक क इति न अक मया क इति उक्तं पूर्वम् अक इति जह क विभक्तिकार्ये कृते जह कः इति रूपं सिद्धं भवति इति एतावान् विशेषः अस्मिन् सूत्रे भवति। सम्यक्। अग्रिमं सूत्रं वयम् अग्रिमे पाठे पठिष्यामः। अग्रिमसूत्रादारभ्य अद्यतनपाठः तावत् अत्रैव उपसंह्रियते। मङ्गलं कुर्मः। श्रौत्रार्हन्ति चणैर्गुण्यैर्महर्षिभिरहर्तिवं तोष्टुयमानोऽप्यगुणो विभुर्विजयते तरां पूर्वार्धे कथितास्तुर्यपञ्चमाध्यायवर्तिनः प्रत्यया अथ कथ्यन्ते तृतीयाध्यायगोचराः एवञ्च
उणादिप्रकरणस्यास्य द्वितीयस्य पादस्य तृतीय एषः पाठः अस्माकं क्रमे सम्पन्नतां गतः। नमः सर्वेभ्यः श्रोतृभ्यः भवद्भ्यः।